अथ अष्टमोऽध्यायः ध्यानम् ॐ अरुणां करुणातरङ्गिताक्षिं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखे रहमित्येव विभावये भवानिम् चंडेचा निहते च मुंडेचा मुंडे चहुलूच सैन्येस क्षैते शुरेश्वर तत कोपराधीन चुंभ प्रतापवन उद्योगमर्वसैन्याना अद्य अद्यर्वबलैर्दैत्या षडशीतिरुदायुधा कम्बूनां चतुरशीतिर्निर्यन्तु स्वबलिर्वृतः कोटिवीर्याणि पञ्चाश दशूराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञयां कालकादौर्हृदा मौर्यां कालकेयास्तथासुरः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपति भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वने पूरयामास धरणी गगनान्तरम् तत सिंहो महानादमतीव कृतवान् नृपा घण्टास्वनेन तन्नादमम्बिकाचोपब्रीहयत् धनुर्ज्या सिंहघण्टानां नादापूरितदिमुखा निनादेर्भीषणे काली जिज्ञे विस्तारिता नना तं निनादमुपासृत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैपरिवारितः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहानामतिवीर्यवलान्वितः ब्रह्मे स गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययौ यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छरिक्ता रसूरान् यद्धुमाययु हंसयुक्ता विमानाग्रे साक्ष्यशूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माडी साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महा बलया प्राप्ता, चंद्ररेखा कौमारी महाहीबलया चंद्ररेखाविभूषणा कौमारीशक्तीहस्ता मयूरवारवाहना युद्धमभ्यायु दैत्या गुहरूपिणी, तथे वैष्णवी शक्तीर्गरुडोपरीस्थिता शंखचक्र गदा खड्गहस्ताभ्युपाय यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिशाप्याययौ तत्र वाराहिं बिभ्रतीतनुं नारसिंहिं दृशिं यस्य सदृशं वपुः प्राप्ता तत्र शटाक्षेप क्षिप्तनक्षत्रसंहति वज्रहस्ता तथैवैन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथाशक्रस्तथैव सा ततः परिवृतास्ताभिो देवशक्तिभिः हन्यतामसुराशीघ्रं मम प्रीत्या चण्डिकां ततो देवी शरीराक् भीषणा चंडिका चण्डिकाशक्तिरत्युग्रा शिवा सतनिना दिनी साचाह धूम्र जटिल निशान म पराजिता दूतत्व गच्छ भगवन, पार्श्व शुम्भ निशुम्भयो ब्रूही शुम्भम निशुम्भम च दान वा वति गर्वितौ ये चान्ये दान वास्तत्र युद्धाय त्रैलोक्यमिन्द्रो लभताम् देवा संतोह बिरभुजः यूयम् प्रयात् पातालम् यदि जीवितुमिच्छतः बलावलेपा दथच्छेद भवन्तो युद्धकाङ्क्षिणः तदा गच्छत त्रिप्यन्तु मत्च्छवा पिषিতেন व यतो नियुक्त दैत्येन तया देव्या शिवः स्वयं शिव सिवा दूतिती ततः साख्यामि तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुरः अमर्षा पूरिता जगमुर्यत्र कात्यायनि स्थितां तत प्रथममेवाग्रे सरशक्त्रुष्टिवृष्टिभि ववर्षरुद्धतामर्षास्तां देवी ममरारयः सा च तान् प्रहितान् बाणान् छूलशक्तिपरश्वधान् चछेदा लीलाया ध्मात धनरमुक्तेर काली शूलपात विदारितां फड़वांग पोथीतां व्यच्चरत्तदां कमण्डलो जलाक्षेप, हत हतौ जसः ब्रह्माणि चाकरोच्छत्रुन् येन येन स्मधावते माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवे दैत्याञ्जघानकौमारे तथाशक्त्यातिकोपनाम् ऐन्द्रेकुलीशपातेन सतशो दैत्यदानवाहा पेतुर्विदारितापृथिव्यां हृधेरौघप्रवर्षिणः तुण्डप्रहारविध्वस्तां दंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्या चक्रेण च विदारिता नखेर्विदारितांश्चान्यन् भक्षयन्ति महासुरान् नारसिंही चचाराजौ नादापूर्णदिगम्बरां चण्डाट्टहासैरसूरा शिवदुत्यभिदूषितां पेतु पृथिव्यां पथितांस्तांसखादाथसा तदाम् इति मातृगणं क्रुद्धं मर्धयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेसुर्देवारिसैनिकां पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतस्तस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युयोधेशगदापाणीरीन्द्रशक्त्या महासुरः ततश्चेन्द्रिस्वज्रेण रक्तबीजमताडयत् कुलीसेनाहतस्यासु बहुशुश्रावशोणितं शमुतस्तु ततो योधास्तद्रूपास्तत्पराक्रमः यावन्तपतितास्तस्य शरीराद्रक्तबिन्दवः पुरुषा जातास्तद्वीर्यबलविक्रमः ते चापेयुदुस्तत्र पुरुषारक्तसम्भवः समं मातृभिरत्युग्रशस्त्रपातातिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदाम् ववाहरक्तं रक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवीसमरे चैन्यं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रितमसुरेश्वरं वैष्णवीचक्रभिन्नस्य रुधिरस्रावसम्भवे सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरे शक्त्या कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदयादैत्य शर्वा पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्तिशूलादिविर्भुवि पपात रक्तो तेना सुरा। वै पपातो वैरक्तौघस्तेनासछतशोसुरा तैश्सुरासृत्रसुरे जगत जगत् ततो देवा भयमा तान तान्विषणान सुरां दृष्ट्वा प्राहसत्स्वरा उवाच चामुंडे मुंडे वदनं कुरु मत्स्रपातसम्भूतान् रक्तबिन्दुन्महासुरान् रक्त प्रतिच्छत्वं वक्त्रेणानेन वेगिना तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्य क्षीणरक्तो गमिष्यति भक्ष्यमाणस्त्वया चुग्रा न चोत्पश्यन्ति चापरे इत्युक्ता तां ततो देवी शूलेनाभिजघान तं मुखेन कालिजगृहे रक्तबीजस्य शोणितं ततो सा वा जघानाथ तत्र चण्डिकां न चास्या वेदनां चक्रे गदा पातोल्पिकामपि तस्या हतस्य देहात्तु बहु सुस्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता ये स्या रक्तपातान्महासुराः तांसखादाथ चामुण्डा पपौतस्य च शोणितं देवीशूलेन वज्रेण बाणैरसेभिर्यिभि तं चामुंडा पीतशोणीत शपपात मही पृष्ठे शस्त्रसह निरक्त मही पाल रक्तबीजो महासुर ततस्ते हर्षमतुल मपुस्त्रे दशानृप तिषा मातृगणो जातो नर्ता श्रिमदोद्ध श्री पुराणे सवर्ण के मतरे देवी महात्मे अष्टम